प्रत्यक्षं ब्रह्मादि सत्यं वदिष्यामि वक्तारं अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्तिः तच्छन्यो राहुरिवे गातुं यज्ञवतेः दैवे स्वस्तिरुमानुषेभ्यः भूतं देहादुरेशनं जग्नाहस्पतिरे जग्गदुष्मदे यस्वधयोर्वयाद् आयुष्ये झजजप्रधेयम् उभयस्त्रे धजामितम् आशेनाकृतहे शुभाभ्यं ते शमे शोभनमुहूर्तेऽद्य ब्रह्मणे द्वितीय प्रारहात्ते श्वेतवरः कल्पे वैवस्वतरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे मेरो दक्षिणदिग्भागे श्रीरङ्गस्य उत्तरप्रदेशे कृष्णागोदावर्योर्मध्यदेशे अस्मिन् वर्तमानव्यवहारिकचाक्षरमाणेन प्रभवादी नमस्तरानामस्ये श्रीशोभकृतनाम संवत्सरे उत्तरायणे शिशिरऋतौ माघमासे कृष्णपक्षे तृतीयायां भौमवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरणे एवं गुणक्षे श्री पद्मावती गोदादेवी समेत श्री अमरूप वेंकटेश्वर स्वामिनः यजमानस्यः गोत्रोद्भवस्य अल्चल गोत्रोद्भवस्य पैरि राकेश नामधेयस्य रेवती नाम्नः रेहान नामधेयस्य सुचरिता रेड्डी नाम्नः नागल गोत्रोद्भवस्य डॉक्टर अमृतलता नाम्नः पोगुरुळ गोत्रोद्भवस्य मतिपेद्दी सुब्बाराव नामधेयस्य तारा चौधरी नाम्नः इप्पळ्ळ गोत्रोद्भवस्य श्रीमती प्रभादेवी नाम्नः आत्रेयस गोत्रोद्भवस्य श्रीमती नेल्लुट्ल रमादेवी नाम्नः मी गोत्रम अनुकुंटायना క్షమించాలి आरुण्य गोत्रोद्भवस्य घाटिपति धनंजय रेड्डी नामधेयस्य शमन्ता नाम्नः सह कुटुंबानां सह बांधवानां क्षेमस्थैर्य धैर्य वीर्य अभय आरोग्य ऐश्वर्याभिवृद्ध्यर्थं मनोभिष्टफलसिद्ध्यर्थं मनोवाञ्छाफलसिद्ध्यर्थं व्यापारेण व्यवहारेण दशकलक्ष्मी प्राप्त्यर्थं श्री अमरूप वेंकटेश्वर सन्निधौ आचार्य श्रीयस्तेन अष्टोत्तरपूजनं च करिष्ये ओं केशवाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः श्रीकृष्णाय नमः वामनाय नमः श्रीधराय नमः कृष्णेनाय नमः पद्मनाभाय नमः दामोदराय नमः प्रत्यक्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः निरुद्धाय नमः
अरे పంతులు గిట్ల గుర్తుంటుంది పోయే గోవింద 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 अरे అన్న సురేష్ అన్న సురేష్ అన్న సురేష్ అన్న సురేష్ అన్న బ్రహ్మణో దేవ హృదయనాదాం తుషి తస్మై బ్రహ్మణ్యస్యాయ ఆయుష్మంతోదాం నమః వాకయే దేవైరం ప్రణయతే బ్రాహ్మణ ఆశేయ ఉద్ధరేత బ్రాహ్మణో వై సర్వాసిదేవైరం దేవతా విరుద్ధరతి యావదేర్వై దేవతాస్తాः సర్వా వేదవిధి బ్రాహ్మణే వసन्ति तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे दिवे नमस्कुर्यात्नां श्रीलङ्केत्तये एता एव देवताः प्रीणाति प्रियाणाद्भुतगात्राय कामितार्थप्रदाये श्रीमद्वेङ्कटनाथाय श्रीनिवासाय मङ्गलम् पद्मावती गोदादेवी श्रीअमृतवेङ्कटेश्वर स्वामी परिपूर्णकृपाकटाक्षसिद्धिरस्तु उन्नतोन्नताभिवृद्धिरस्तु बोलो तो मुझे वो तो विद्या माझ्या